हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनम्। अत्र प्रथम अध्यायस्य तत्र अर्जुनः यदा विषादं प्राप्नोति तदानीं सः मोहेन किं किं वदति अथवा मोहेन कथं तत्र युद्धं त्यक्तव्यम् इत्यस्य समर्थनं करोति इत्येतद् वयं दृष्टवन्तः। तथा वयम् अद्यापि कांश्चन श्लोकान् वयं पश्यामः। अत्र आदौ सः सेनां पश्यति, उभयत्रापि सेनां पश्यति। तत्र दृष्ट्वा तत्र शोकः भवति अर्जुनस्य। 30 श्लोकपर्यन्तं तत्र शोकः भवति। पुनः शोकप्रभावेन सः किं करोति इत्येतत् तत्र उक्तम्। ततः परं शोकेन सः मूढः भवति, तन्नाम मोहाविष्टः भवति। तदानीं पुनः मोहेन सः चिन्तयति, एतद् युद्धं न करणीयम्, एतद् युद्धं त्यक्तव्यम् इति सः चिन्तयति। अतः किमर्थं त्यक्तव्यं, किमर्थं न करणीयम् इत्यत्र बहूनि कारणानि उपस्थापयति अर्जुनः। अत्र मोहेन एतत् सर्वं सः करोति इति ज्ञेयम्। तत्र बहूनि कारणानि कथम् उपस्थापयति इति चेत् तत्र सः धर्मशास्त्रमेव सः स्वीकरोति, तदाधारीकृत्य एव सर्वाणि कारणानि उपस्थापयति। इत्युक्ते वस्तुतः अत्र कः अथवा कः क्लेशः अथवा का समस्या इति पृच्छामश्चेत् अत्र सामान्यधर्मः भवति न कस्यचित् हिंसा करणीया इति, परन्तु विशेषधर्मः भवति क्वचित्। वस्तुतः क्षत्रियाणां विशेषधर्मः भवति रक्षणार्थं हिंसा कार्या इति। अत्र अनयोः वैरुध्यम् अत्र दृश्यते। अतः मोहेन सः किं चिन्तयति, सामान्यधर्मं सः अनुसर्तुम् इच्छति। अतः तत् समर्थयितुं सः धर्मशास्त्रमेव स्वीकृत्य सः समर्थनं करोति इति अत्र ज्ञेयम्। अत्र पश्यामः चेत् निमित्तानि च पश्यामि इत्यस्मात् आरभ्य सः आरम्भं करोति बहूनि कारणानि वक्तुं। तथा प्रथमं तत्र पापमेव भवति, पुण्यं न भवति। 37-तमश्लोकपर्यन्तं सः वदति। 31-तमश्लोकादारभ्य 37 श्लोकपर्यन्तम् अत्र एतेन कार्येन श्रेयः न पश्यामि, अत्र पापकार्यमेव भवति। अतः अस्माकं पुण्यं न भवति, पापमेव भवति इति सः वदति। ततः परं पुनः धर्माधर्मविचारं करोति सः। तत्तु 38-तमश्लोकादारभ्य 44 श्लोकपर्यन्तं सः धर्माधर्मविचारं करोति। सः कथं करोति चेत् तत्र यद्यपि एते जनाः मूढजनाः इत्युक्ते धार्तराष्ट्राः मूढजनाः न पश्यन्ति, परन्तु वयम् एतत् सर्वं वयं पश्यामः। किं वयं पश्यामः, मित्रद्रोहेण पातकं भवति, कुलक्षयकृतदोषः भवति, एतद् वयं पश्यामः। अतः कुलस्य नाशः भवति इति वयं जानीमः। यदि कुलक्षयः भवति तर्हि कुलधर्माः अपि, सनातनाः कुलधर्माः अपि नश्यन्ति। पुनः यदि कुलधर्माः नष्टाः भवन्ति तदानीं सम्पूर्णं कुलमपि अधर्मः भवति इति सः उपस्थापयति। यदि कुलम् अधर्मः भवति तर्हि तत्र कुलस्त्रियः अपि दुष्टाः भवन्ति। यदि स्त्रियः दुष्टाः भवन्ति तर्हि तत्र वर्णसङ्करः जायते। यदि वर्णसङ्करः भवति तत्तु अस्माकं कुलस्य तथा कुलघ्नानां च नरकाय कल्पते इति सः वदति। पुनः यदि सङ्करः जायते पुनः तेन पितॄणां पिण्डोदकक्रियाः न भवन्ति। अतः पिण्डोदकक्रियाणां लुप्तत्वे पुनः पितरः पतन्ति, इत्युक्ते उत्तमलोकं न प्राप्नुवन्ति। अतः अधस्तनलोकं पतन्ति पितरः अपि इति वयं गतकक्षायां वयं दृष्टवन्तः। 43-तमः श्लोकः। दोषैरेतैर्खुलघ्नानां
वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। अत्र पदच्छेदः दोषैः एतैः खुलग्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माः च शाश्वताः। अत्र दोषैरेतैः इत्यत्र विसर्गस्य रेफादेशः, पुनः एतैः कुलग्नानां तत्र न कोऽपि प्रभावः विसर्गस्य, पुनः वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च, तत्र कुलधर्माश्च तत्र विसर्गस्य सत्त्वे पुनः श्चुत्वसन्धिः भवति, अतः कुलधर्माश्च इति, पुनः ततः परं शाश्वताः। अत्र पदपरिचयं पश्यामश्चेत् कुलग्नानाम् इत्यत्र कुलग्नः इत्युक्ते कुलं यः नाशयति सः कुलग्नः, कुलं हन्ति इति कुलग्नः, कुलस्य हन्ता इति अर्थः। अतः कुलग्नः नाम तद् कृदन्तपदं वर्तते। यः कुलं नाशयति सः कुलग्नः, तेषामिति कुलग्नानाम्। पुनः वर्णसङ्करकारकैः, अत्र वर्णसङ्करकारकः इति प्रथमा एकवचनान्तं रूपम्। अत्र वर्णस्य सङ्करः वर्णसङ्करः, पुनः वर्णसङ्करस्य अथवा वर्णसङ्कराणां कारकः कारकाः इति वर्णसङ्करकारकैः इति तृतीया बहुवचनं। पुनः जातिधर्माः इत्यत्र जातेः अथवा जातीनां धर्माः, पुनः कुलधर्माः कुलानां धर्माः। अत्र पदपरिचयः जातः इति मन्ये। अत्र वस्तुतः जातिधर्मः इत्यनेन वर्णधर्मः एव अत्र उच्यते। ब्राह्मणक्षत्रिय वर्णाः सन्ति खलु, तेषां धर्माः अत्र उच्यन्ते जातिधर्माः इत्यनेन। कुलधर्माः इत्यनेन तत्र वंशधर्माः उच्यन्ते। तत्र पुनः अन्वयं पश्यामश्चेत् अत्र उत्साद्यन्ते इति क्रियापदम्। उत्साद्यन्ते नाम अत्र उत्साद्यन्ते इत्येतत् क्रियापदं पश्यामः चेत् पुनः उदुपसर्गपूर्वक सो धातोः निच् प्रत्यये कृते पुनः कर्मणि प्रयोगे प्रथमपुरुष बहुवचनरूपम् उत्साद्यन्ते इति। अत्र उत्साद्यन्ते नाम नाश्यन्ते इति अर्थः, अतः नाशः क्रियते इति अत्र अर्थः भवति। अत्र उत्साद्यन्ते एतत्तु कर्मणि रूपं, तर्हि तत्र केषां नाशः अत्र भवति चेत् तत्र कुलधर्माः तथा जातिधर्माः च उत्साद्यन्ते। जातिधर्माः तथा कुलधर्माः च नाश्यन्ते, इत्युक्ते जातिधर्माणां कुलधर्माणां च नाशः भवति, नाशः क्रियते इति अर्थः। पुनः कीदृशाः धर्माः एते? शाश्वताः धर्माः, सनातनाः धर्माः इमे शाश्वताः सनातनाः जातिधर्माः कुलधर्माः च नाशं प्राप्नुवन्ति अथवा उत्साद्यन्ते। पुनः अत्र उत्साद्यन्ते इत्यस्य कर्ता कः नाशं करोति? अत्र कर्ता तु दोषाः। अत्र दोषाः नाशं कुर्वन्ति, अतः दोषैः उत्साद्यन्ते इति रूपम्। अत्र दोषैः एतैः दोषैः पुनः एतद् विशेषणं भवति। कीदृशैः दोषैः? वर्णसङ्करकारकैः एतैः दोषैः कुलधर्माः अथवा धर्माः उत्साद्यन्ते। अत्र कीदृशः दोषः अयं? वर्णसङ्करं करोति इति वर्णसङ्करकारकः, इत्युक्ते अतः दोषः वर्णसङ्करं करोति, तादृशवर्णसङ्कर कुर्वाणः दोषः एतेषां धर्माणां नाशं करोति इति तत्र अर्थः। पुनः केषां दोषाः इमे? अत्र कुलग्नानां दोषाः। अत्र कुलस्य न, अत्र कुलग्नानां, यः कुलं नाशयति सः कुलग्नः, अथवा ये कुलं नाशयन्ति तेषां दोषाः एतान् धर्मान्
नाशयन्ति इति तत्र अर्थः भवति। अत्र सरलः एव अर्थः। Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.